राम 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 सर्वेभ्यः स्वागतम्। वेलकम टू क्लास 10 ऑफ लर्निंग टू चैंट नारायणीयम्। वी विल स्टार्ट विद द ध्यान श्लोकास्। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहस्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरौ। श्रीकांतो मातुलो यस्य जननी सर्वमंगला जनक शंकरो देवः तं वंदे कुंजराननं। पीतांबरं करविराजित शंखचक्रकौमोदकी सरसिजं करुणासमुद्रं राधा सहाय मति सुंदर मंदहासं वातालयेश मनीषं हृदि भावयामि। We will start with the revision of the third dashaka today. Spooky, you can begin from third dashaka shloka 1. अथ तृतीयं दशकम् पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान्मन्ये समधिगत सर्वाभिलषितान्। गदक्लिष्टं कष्टं तव चरणसेवा रसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयां। भवत्पादां भोजस्मरणरसिको नाम निवहान् अहं गायं गायं कुहचन विवत्स्यामि विजने। कृपाते जाता चेत् किमिव न हि लभ्यन्तनुभृतां मदीय क्लेशौह प्रशमन दशा नाम कियती। न के के लोकेऽस्मिन्न निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते। मुनि प्रौढा रूढा जगति खलु गूढात्मगतयः भवत्पादां भोजस्मरण विरुजो नारद मुखाः। चरन्तीश स्वैरं सतत परिनिर्भात परचित् सदानन्दाद्वैत प्रसर परिमग्नाः किमपरम्। भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका। न चेद्व्यासस्योक्तिस्तव च वचनन्नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम्। भवद्भक्तिस्तावत् प्रमुखमधुरात्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी। पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम्। विधूय क्लेशान्मे कुरु चरणयुग्मं धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ। हवन्मूर्त्या लोके नयनमथ ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते।
प्रभूताधिव्याधि प्रसभ चलिते मामक हृदि त्वदीयं तद्रूपं परमरस चिद्रूपमुदीयात् उदञ्च द्रोमाञ्चो गलित बहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु परञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं मरुद्गेहाधीश त्वयि खलु परञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरद गदभारं प्रशमयन् भवद्भक्तोत्तं संझटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणायावदुदीयात् अहं तावद्देव प्रहित विविधार्थ प्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्ति व्यक्तं नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते. वेरी गुड. नाउ रम्या अन्म्यूट योरसेल्फ. स्टार्ट विद दशकम् 4. कल्यतां मम कुरुष्वतावतीं कल्यते भवदुपासनयया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिभिर्यमैः आप्लवादि नियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्या स्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारयेमधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते त्वत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः तत्समास्वदन तत्समास्वदनरूपिणीं स्थितिं
त्वत्समाधि मयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभे मयि च धारणादिकम् इत्थमभ्यस्तन निर्भरोल्लसत त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः संचरेम शुक नारदादिवत। Very good. So now we will go on to the new shloka. Ramya, repeat after me. Tvatsamadhi. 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 विजयेतु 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 यः पुनः मंक्षु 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 मोक्षरसिकः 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 क्रमेण वा क्रमेण वा क्रमेण वा योगवश्यम् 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 अनिलम् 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 षडाश्रयैः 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 उन्नयत्यज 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 सुषुम्नया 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 शनैः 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 त्वत्समाधि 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 विजयेतु यः पुनः विजयेतु यः पुनः विजयेतु यः पुनः मंक्षु मोक्ष मंक्षु मोक्ष मंक्षु मोक्ष रसिकः क्रमेण वा रसिकः क्रमेण वा रसिकः क्रमेण वा योगवश्यमनिलम् I am not able to hear you, Ramya. Ramya? Yes. योगवश्यमनिलम् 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 षडाश्रयैः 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 उन्नयत्यज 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 सुषुम्नयाशनैः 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 त्वत्समाधि विजये त्वत्समाधि विजये त्वत्समाधि विजये तु यः पुनः तु यः पुनः तु यः पुनः त्वत्समाधि विजये तु यः पुनः त्वत्समाधि विजये तु यः पुनः त्वत्समाधि विजये तु यः पुनः मंक्षु मोक्षरसिकः मंक्षु मोक्षरसिकः मंक्षु मोक्षरसिकः क्रमेण वा क्रमेण वा क्रमेण वा
योगवश मंक्षु मोक्ष रसिक क्रमेण वा मंक्षु मोक्ष रसिक क्रमेण वा मंक्षु मोक्ष रसिक क्रमेण वा योगवश्यमनिलम् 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 षडाश्रयैः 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 योगवश्यमनिलम् षडाश्रयैः योगवश्यमनिलम् षडाश्रयैः योगवश्यमनिलम् षडाश्रयैः योगवश्यमनिलम् षडाश्रयैः योगवश्यमनिलम् षडाश्रयैः उन्नयत्यज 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 सुषुम्नयाशनैः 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 उन्नयत्यज सुषुम्नयाशनैः उन्नयत्यज सुषुम्नयाशनैः उन्नयत्यज सुषुम्नयाशनैः त्वत्समाधि विजयेतु यः पुनः मंक्षु मोक्ष रसिक क्रमेण वा योगवश्यमनिलम् षडाश्रयैः योगवश्यमनिलम् षडाश्रयैः उन्नयत्यज सुषुम्नयाशनैः गुड श्लोक 10 स्फूर्ति रिपीट आफ्टर मी लिंगदेहम् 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 अपि संत्यजन् अपि संत्यजन् अपि संत्यजन् अथः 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 लीयते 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 त्वयि परे त्वयि परे त्वयि परे निराग्रहः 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 ऊर्ध्वलोक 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 कुतुकीतु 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 मूर्धतः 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 सार्धमेव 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 करणैः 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 निरीयते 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 लिङ्गदेहमपि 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 सन्त्यजन्नथः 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 लीयते त्वयि लीयते त्वयि लीयते त्वयि परे निराग्रहः परे निराग्रहः परे निराग्रहः ऊर्ध्वलोककुतुकी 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 तु मूर्धतः तु मूर्धतः तु मूर्धतः सार्धमेव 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 करणैर्निरीयते
करणैर्निरीयते करणैर्निरीयते लिङ्गदेहमपि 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 सन्त्यजन्नथः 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 लिङ्गदेहमपि सन्त्यजन्नथः लिङ्गदेहमपि सन्त्यजन्नथः लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि लीयते त्वयि लीयते त्वयि परे निराग्रहः परे निराग्रहः परे निराग्रहः लीयते त्वयि परे निराग्रहः लीयते त्वयि परे निराग्रहः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी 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 खकार महाप्राण ऊर्ध्वलोककुतुकी ऊर्ध्वलोककुतुकी तुमूर्धतः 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 ऊर्ध्वलोककुतुकी तुमूर्धतः ऊर्ध्वलोककुतुकी तुमूर्धतः ऊर्ध्वलोककुतुकी तुमूर्धतः सार्धमेव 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 करणैर्निरीयते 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 सार्धमेव करणैर्निरीयते सार्धमेव करणैर्निरीयते सार्धमेव करणैर्निरीयते लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी तुमूर्धतः सार्धमेव करणैर्निरीयते In the ninth shloka, there is a small spelling mistake in Sushumnaya. It should be the other Tavargana, Tatadadhana. The mistake, it is the Tatadadhana. I will change it. It is Sushumnaya Shanaihi. I will change it. Shloka number 11. As I said, we have five more shlokas in Dashaka 4. It is a big Dashakam. Raghunandan Anna, repeat that to me. अग्निवासर अग्निवासर वलर्क्ष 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 पक्षगैः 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 उत्तरायण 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 जुषाच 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 दैवतैः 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 प्रापितः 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 रविपदम् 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 भवत्परः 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 मोदवान् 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 ध्रुवपदान्तम् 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 ईयते ईयते ईयते
अग्निवासर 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 वलर्क्ष पक्ष गैः उत्तरायण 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 जुषा च दैवतैः जोषा च दैवतैः जोषा च दैवतैः प्रापितो रविपदम् प्रापितो रविपदम् प्रापितो रविपदम् भवत्परः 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 मोदवान् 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 ध्रुवपदान्तमीयते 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 अग्निवासरवलर्क्ष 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 पक्षगैः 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 अग्निवासरवलर्क्षपक्षगैः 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 उत्तरायणजुषा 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 च दैवतैः च दैवतैः च दैवतैः उत्तरायणजुषा च दैवतैः उत्तरायणजुषा च दैवतैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदम् प्रापितो रविपदम् प्रापितो रविपदम् भवत्परः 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 प्रापितो रविपदम् भवत्परः प्रापितो रविपदम् भवत्परः प्रापितो रविपदम् भवत्परः मोदवान् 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 ध्रुवपदान्तमीयते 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 मोदवान् ध्रुवपदान्तमीयते मोदवान् ध्रुवपदान्तमीयते मोदवान् ध्रुवपदान्तमीयते अग्निवासरवलर्क्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते Very good. We go to stop at 12. Tanya, repeat after me. Asthitaha. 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 Atha. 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 Maharalaye yada. महरालये यदा महरालये यदा शेषवक्त्र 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 दहनोष्म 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 दहनोष्मना दहनोष्मणा दहनोष्मणा अर्ध्यते अर्ध्यते
अर्ध्यते ईयते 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 भवदुपाश्रयः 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 तदा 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 वेधसः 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 पदमतः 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 पुरैव वा पुरैव वा पुरैव वा आस्थितोऽथ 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 महरालये यदा महरालये यदा महरालये यदा शेषवक्त्र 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 दहनोष्मणार्ध्यते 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 ईयते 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 भवदुपाश्रयस्तदा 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 वेधसः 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 पदमतः पुरैव वा पदमतः पुरैव वा पदमतः पुरैव वा आस्थितोऽथ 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 महरालये यदा महरालये यदा महरालये यदा आस्थितोऽथ महरालये यदा आस्थितोऽथ महरालये यदा आस्थितोऽथ महरालये यदा शेषवक्त्र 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 दहनोष्मणार्ध्यते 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 शेषवक्त्र दहनोष्मणार्ध्यते शेषवक्त्र दहनोष्मणार्ध्यते नार्ध्यते शेषवक्त्र दहनोष्मणार्ध्यते ईयते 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 भवदुपाश्रयस्तदा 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 ईयते भवदुपाश्रयस्तदा ईयते भवदुपाश्रयस्तदा ईयते भवदुपाश्रयस्तदा वेधसः पदमतः वेधसः पदमतः मेधसः पदमतः पुरैव वा पुरैव वा पुरैव वा वेधसः पदमतः पुरैव वा मेधसः पदमतः पुरैव वा मेधसः पदमतः पुरैव वा आस्थितोऽथ महरालये यदा शेषवक्त्र दहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा मेधसः पदमतः पुरैरव मेधसः पदमतः पुरैव वा So here, this shloka is a little difficult in the sense the first line,
Asthitotha. So there are three takaras where two are mahaprana and the one in between is alpaprana. So the panelist Ramya also said it correctly. She has pronounced very well. You listen to it clearly. Where many of you are finding difficulty with mahaprana, you have to be very careful here. So asthi is mahaprana. You have to push that air out of the lung. So when you're trying to pronounce mahaprana and you're not getting it, try to tell only a couple of letters together. Don't try to tell the whole line together. Just keep try to repeat asthi. That's all. That thi should come. And then the next is to. It is just to. There is no effort over there. So it is asthito, asthito. Then again you have the tha. So it is asthito tha, asthito tha. So when you practice and you want to get the perfection there, and you yourself know you're not getting the perfection, so you have to repeat only that part. You should not try to keep repeating the whole sentence again and again. When you want to get some very difficult part to pronounce, just go letter, two letters, three letters, four letters. It's okay even if the word does not really make sense. So here asthi does not make any sense. But when you want to get the pronunciation right, you have to go that way. Then later when you get the pronunciation right, then you have to see whether it is grammatically right what I'm spitting. But even for children, when you are teaching like 3 or 4 year olds or young children who will not understand the grammar part of it or the pada. So for them, you have to spit it at whichever place it is easiest to pronounce, and so that they get the pronunciation in the most perfect manner. Even the second line, if you see, there is a lot of shakara, shankarasha, and the shanmukhasha. So it is shesha vatra dahanoshma nardyate. So there is the shankasha followed by the tavargana, right? So it is, as such, it is not very difficult to tongue twist, but the thing is there are slight subtle pronunciation that you have to keep in mind. Shesha vatra dahanoshma nardyate. So that when you pronounce it that way, it gives more perfection. So take it part by part and practice it that way. Shloka number 13. Spurti. Tatrava. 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 Tava pade tava. Tava pade tava. Tava pade tava. Vasanne. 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 Prakrita pralaya. Prakrita pralaya. Prakrita pralaya. Eti muktatam. Eti muktadam, eti muktadam. Svechaya. Svechaya, svechaya. Khalupura. Khalupura, khalupura. Vimuchyate. Vimuchyate, vimuchyate. Sambibhidya. Sambibhidya, sambibhidya. Jagadandam. Jagadandam, jagadandam. Ojasa. Ojasa, ojasa. Tatrava. Tatrava, tatrava. Tava pade tava vasanne. Tava pade tava vasanna. Tava pade tava vasanna. Prakrita pralaya. Prakrita pralaya. Prakrita pralaya. Eti muktatam. Eti muktadam. Eti muktadam. Svechaya khalu. Svechaya khalu, svechaya khalu. Pura vimuchyate. Pura vimuchyate, pura vimuchyate.
संविभिद्य जगदंडमोजसा जगदंडमोजसा तत्र वातव पदेथवावसन् तत्र वा तव पदेथवावसन् प्राकृतप्रलय एति मुक्तताम् प्राकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदंडमोजसा संविभिद्य जगदंडमोजसा तत् नो यू कैन रिपीट द होल श्लोक तत्र वा तव पदेथवावसन् प्राकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदंडमोजसा गुड श्लोक दिस दशका इज अ लिटिल इजियर द वर्ड्स एंड द मीटर इज अ लिटिल इजियर सो इट इज गोइंग फास्ट एंड इट इज नॉट वेरी डिफिकल्ट टू प्रोनाउंस सो देयर आर नॉट मेनी very difficult points raghunandan anna shloka 14 tasya cha kshitipayo maho nila द्योमहत् प्रकृति सप्तकावृतीः तत्तदात्मक तया विशन सुखी सो हियर आत्मकतया इज वन वर्ड जस्ट फॉर स्पिटिंग सेक आई जस्ट स्पिटेड इट आत्मक एंड तया बट आत्मकतया इज वन वर्ड याति ते पदमनावृतम् विभो तस्य च क्षितिपयो महोनिल
क्षितिपयो महो नील क्षितिपयो महो नील द्यो महत् प्रकृति द्यो महत् प्रकृति द्यो महत् प्रकृति सप्तकावृतीः सप्तकावृतीः तत्तदात्मकतया विशन्सुखी याति ते पदमनावृतं विभो तस्य च क्षितिपयो महो नीलद्यो महत् प्रकृति सप्तकावृतीः तस्य च क्षितिपयो महो नीलद्यो महत् प्रकृति सप्तकावृतीः तत्तदात्मकतया विशन्सुखी याति ते पदम् अनावृतं विभो तत्तदात्मकतया विशन्सुखी याति ते पदमनावृतं विभो तस्य च क्षितिपयो महो नीलद्यो महत् प्रकृति सप्तकावृतीः तत्तदात्मकतया विशन्सुखी याति ते पदमनावृतं विभो Shloka number 15, Ramya, repeat after me. Last shloka of this dashakam. Archiradi. Gatimidrishim. Vrajan. Vichyutim. Nabhajate. Jagatpate. Sachidatmaka. सच्चिदात्मका भवद्गुणोदयान् उच्चरन्तम् अनिलेश
अनिलेश पाहि माम पाहि माम पाहि माम अर्चिरादि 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 गतिमीदृशीं व्रजन् गतिमीदृशीं व्रजन् गतिमीदृशीं व्रजन् विच्युतिन्न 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 भजते जगत्पते भजते जगत्पते भजते जगत्पते सच्चिदात्मक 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 भवद्गुणोदयान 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 उच्चरन्तमनिलेश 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 पाहि माम पाहि माम पाहि माम अर्चिरादिगतिम् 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 ईदृशीं व्रजन् ईदृशीं व्रजन् ईदृशीं व्रजन् अर्चिरादिगतिमीदृशीं व्रजन् व्रजन् अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिन्न भजते विच्युतिन्न भजते विच्युतिन्न भजते जगत्पते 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 विच्युतिन्न भजते जगत्पते विच्युतिन्न भजते जगत्पते विच्युतिन्न भजते जगत्पते सच्चिदात्मक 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 भवद्गुणोदयान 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 सच्चिदात्मक भवद्गुणोदयान सच्चिदात्मक भवद्गुणोदयान सच्चिदात्मक भवद्गुणोदयान उच्चरन्तमनिलेश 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 पाहि माम पाहि माम पाहि माम उच्चरन्तमनिलेश पाहि माम उच्चरन्तमनिलेश पाहि माम उच्चरन्तमनिलेश पाहि माम अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये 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 अष्टाङ्गयोगवर्णनम् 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 योगसिद्धिवर्णनम् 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 चेति चतुर्थं दशकं समाप्तम् चेति चतुर्थं दशकं समाप्तम्
चेति चतुर्थं दशकं समाप्तम्। इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम्। इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। Now I will repeat the whole of the fourth dashakam from the beginning to the end. Also, some students have volunteered to cut out the part where I recite the whole dashakam, and they have made videos and MP3. So I will upload that also separately on YouTube, since a lot of people have been asking for the separate recitation of the dashakams. And so some students have volunteered, and I thank them all. I will be uploading those videos on YouTube. You can go through them. Now I just keep the whole of the fourth dashakam. Also, just now we saw in this ninth shloka, the sushumnaya shanaihi that is there. So I said it changes to tata dadhana nakara. I think there is a vikalpa, because in some yoga shastras or some other tantric thing, we see the sushumna nadi when we say, they use the tata dadhana also. But since we are following the SN Shastri book, as I said, in the SN Shastri book, it is sushumna with tata dadhana. So we will stick to that. In some book, it might be with this nakara, which may also not be wrong, but we will stick to the tata dadhana. So that is the thing for now. After I recite the whole of the fourth dashakam, we will have a revision of third dashakam and some questions if we have time. Atha chaturtham dashakam kalyatam mama purushvatavatim kalyate bhavadupasanayaya spashtamashtavidhayogacharyaya पुष्टया शुतव तुष्टिमाप्नुयाम्। ब्रह्मचर्य दृढतादिभिर्यमैः आप्लवादि नियमैश्च पाविताः। कुर्महे दृढममी सुखासनम् पङ्कजाद्यमपि वा भवत्पराः। तारमन्तरनुचिन्त्य सन्ततम् प्राणवायुमभियम्य निर्मलाः। इन्द्रियाणि विषयादथापहृत्यास्महे भवदुपासनोन्मुखाः। अस्फुटेव पुषिते प्रयत्नतः धारयेमधिषणाम् मुहुर्मुहुः। तेन भक्तिरसमन्तराम् उद्वहेम भवदङ्घ्रिचिन्तकाः। विस्फुटावयवभेदसुन्दरम् त्वद्वपुः सुचिरशीलनावशामे ध्यानयोगनिरता। I don't know if there was a break in between. Panelists, can you tell me if there was a break in between, one of you? There was some lag in the audio and the screen what you are showing, and then there was an overlap of your previous voice. Okay, then I will repeat from shloka number 4 again. Just take from अस्फुटे वपुषिते प्रयत्नतः धारयेमधिषणाम् मुहुर्मुहुः। तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः। विस्फुटावयवभेदसुन्दरम्
त्वद्वपुःसुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरसरूपमन्तरम् ब्रह्मरूपमयितेव भासते स्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रितः पुनरतः परिच्युतौ आरभे महि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजयेतु यः पुनः मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यज सुषुम्नयाशनैः लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकी तु मूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलर्क्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदबन्ध्रुवपदान्तमीयते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मनार्द्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽथ वा वसन् प्राकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य च क्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशं सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते राम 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 नाउ दोस हु वांट टू रिसाइट वी हैव नॉट हैड रजिस्ट्रेशन फॉर द पास्ट टू क्लासेस आई एम गोइंग टू लोअर ऑल द हैंड्स डू नॉट रेज योर हैंड्स नाउ आई विल लोअर ऑल द हैंड्स एंड देन यू रेज योर हैंड्स now you can all raise your hands for chanting. Yeah, we will start from third dashakam for chanting. Once we finish the chanting till fourth dashakam halfway, then if we have time, we will take some questions. Those who have previously chanted in the past 2 or 3 weeks, please do not raise your hands so that I can give chance to others. ब्रह्मतबरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममु
अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान्। गुड, व्हाट्स योर नेम? बलराम। बलराम, हाउ ओल्ड आर यू? आई एम 9। ओके, गुड। सो यू कैन कॉन्सेंट्रेट मोर ऑन द महाप्राणस। एज आई टोल्ड यू, एज आई वाज टेलिंग टुडे, जस्ट रिपीट दोस पार्ट्स वेयर द महाप्राणस कम्स and concentrate and give the extra stress there. Like aham dhanyan manye. Okay, very good recitation. Very good. So after reciting, please mute yourself. I will not be able to. Radha Satish. Ram Ram Ram. Namaskaram. नमस्कारम। नमस्कार, नमस्कार, यस। कतक्लिष्टं कष्टं तव चरण सेवास परेहि। द फर्स्ट टू लाइंस टुगेदर। कतक्लिष्टं कष्टं तव चरण सेवा sevar sam sabare, p is also added in this, right? Hello, so you have both the lines together, forget brackets and tell. Kataklishtam kashtam tava charana sevar sabare p, correct? स्मरण रसिको नाम निवहान् अहं गायं गायं दुहसन विवक्ष्यामि विजये। गुड, थैंक यू। डेड फेजर, कृपावते जाता चेत् किमिव नहि लभ्यं तनुभृता मदीय क्लेशोघं प्रशमनदशा। देयर इज नो क्लेशोघं। क्लेशोघ क्लेशोघ प्रशनमदशा नाम कियति न के के लोकेस्मिन् निशमयि शोकाभिरहिता भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते। सो अगेन दैट विदधते, लुक एट द महाप्राणास एंड देन चैंट मोर, कॉन्सेंट्रेट ऑन दैट। व्हाट इज योर नेम? अंशुमन श्रीकांत। ओके, so just change the name so that when I call you, I don't call you dead phaser on this thing. Yeah. Okay, Anand Rama. Ram Ram. Yes, Anand Rama, you are unmuted. Muni Praudharudha Jagati Kalu Pudhatma Ghatayo Bhavat Padam Bhoja Smarana Virujo Narada Mukha Charandi Satsvairam Satata Parinirbhata Parachit Sadanandatvaita Prasara Parimagna Kimaparam. Very good, well recited. Good. Aparna Bayo. Ram Ram. Okay, the question is. अपर्णा भयो, राम राम, यू आर अनम्यूटेड।
Shloka number 5. I can't hear you. Ram Ram. Okay, we'll come back to you later. Vanamala. Vanamala, Ram Ram. Namaskaram. भवद्भक्ति प्रीता भवतु मम सैव प्रशमयेत् अशेष क्लेशौघं न खलु हृदि सन्देहकणिका न चेद्वासस्योक्तिस्तव च वचनं नैगमवचः भवेन्मिथ्यारध्या पुरुषवचन प्रायमखिलम् Could you hear me? Hello? Okay. Your audio is very cut. I am not able to hear continuously. Shall I recite it once again? Very well. And the last two lines, there is a lot of lag and cutting. So the first two lines, I think you were told very well. So Shall I repeat it again? You seem to have recited well. I will just move on to the next shloka. Nambiyur Giri. Ram Ram. Baba. Yes. Slogan number 4, 5. श्लोकम भवत् भक्तिस्पीता भवतु मम सैव प्रसमयेत् अशेष क्लेशौघं न खलु हृदि सन्देहघनिका न चेत्या संशोक्तिस्तवश्च वचनं नैकमवचः भवेन्मिथ्या रत्या पुरुषवचनप्रायमखिलं राम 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 I am not able to hear anyone clearly. Your voice also breaking. Is it a problem on my side, the net? Because all voice breaking. One person, because I... Ram Ram. Can I repeat? Ram Ram. Ram Ram. Okay, one of you, okay. On the chat, can one of you tell me if my voice is being heard continuously? Yes, the audience chat. You are coming. It is coming. Yeah, I can hear you, but you are breaking again. Okay. Can I repeat? Ram Ram? Ha, now it's better. Yes, yes. Bhavat bhakti spita bhavadu mama saiva prasamayet ashesha kleshaugam na kaluhriti sandeka ganika na chetya samsyokti stavat chavachanam naika mavachaha bhavemitya radya purusha vachana prayamakilam. Ram Ram. Ah, very good. So now I'm able to hear. Thank you. I think the problem, there was something on my side. Good, well recited. It was nice. Thank you.